नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डम् 91तमः सर्गः। भरद्वाजादित्यम् कृतबुद्धिं निवासाय तत्रैव समुनिस्तथा भरतं कैकेयी पुत्रम् आतिथ्येन न्यमन्त्रयत्। अब्रवीद् भरतस्त्वेनं नन्विदं भवदा कृतं पाद्यम् अर्घ्यं तथातिथ्यं वने यदुपपद्यते। अतोवाच भरद्वाजः भरतं प्रहसन्निव जाने त्वां प्रीतिसंयुक्तं तुष्येस्त्वं येन केनचित् सेनायास्तु तवैतस्याः कर्तुमिच्छामि भोजनं मम प्रीतिर्यथा रूपा त्वमर्हो मनुजाधिप। किमर्थं चाभिनिक्षिप्य दूरे बलमिहागतः कस्मान्नेहोपयातोऽसि सबलपुरुषर्षभ। भरतप्रत्युवाचेदं प्राञ्जलिस्तं तपोधनं ससैन्यो नोपयातोऽस्मि भगवन् भगवद्भयाद्। राज्ञा च भगवन्नित्यं राजपुत्रेण वा सदा यत्नतः परिहर्तव्या विषयेषु तपस्विनां। वाजिमुख्या मनुष्या च मत्ताश्च वरवारणाः प्रच्छाद्य भगवन् भूमिं महती मनुयान्ति मां। ते वृक्षानुदगं भूमिम् आश्रमेषूढजांस्तदा न हिंस्युर्दितेनाहम् एक एव समागतः। आनीयतामितः सेनेत्याज्ञप्तः परमर्षिणा ततस्तु चक्रे भरतः सेनाया समुपागमम्। अग्निशालां प्रविश्याद पीत्वापरिमृज्य च आदित्यस्य क्रियाहेतोः विश्वकर्माणमाह्वयन्। आह्वये विश्वकर्माणम् अहं त्वष्टारमेव च आदित्यं कर्तुमिच्छामि तत्र मे संविधीयताम्। आह्वये लोकपालां स्त्रीन् देवां शक्रमुखांस्तथा आदित्यं कर्तुमिच्छामि तत्र मे संविधीयताम्। प्राक्स्रोतश्चया नद्यः प्रत्यक्स्रोतस एव च पृथिव्यामन्तरिक्षे च समायान्त्वद्य सर्वशः। अन्यास्रवन्तु मैरेयं सुरामन्या सुनिष्ठिताम् अपराचोदकं शीतम् इक्षुकाण्डरसोपमम्। आह्वये देवगन्धर्वान् विश्वावसुगहाहूहून् तथैवाप्सरसो देवीः गन्धर्वीच्छाभि सर्वशः। कृताचीमत विश्वाचीं मिश्रकेशीमलम्बुसां नागदन्तां च हेमां च हेमामद्रिकृतस्थलां शक्रं याच्चोपतिष्ठन्ति ब्रह्माणं याच्चयोषितः। सर्वास्तुम्बुरुणा सार्धम् आह्वये सपरिच्छदाः वनं कुरुषु यद्दिव्यं वासो भूषणपत्रवत् दिव्यनारीफलं शश्वत् तत्कौबेरमिहैतु च। इह मे भगवान् सोमः विदत्तामन्नमुत्तमं पक्ष्यं भोज्यं च चोक्ष्यं च लेह्यं च विविधं बहुन् विचित्राणि च माल्यानि पादपप्रच्युतानि च सुरादीनि च पेयानि मांसानि विविधानि च। एवं समाधिना युक्तः तेजसा प्रतिमेन च शिक्षा स्वरसमायुक्तं तपसा चाब्रवीन्मुनिः। मनसा ध्यायतस्तस्य प्राङ्मुखस्य कृताञ्जलेः आजग्मुस्तानि सर्वाणि दैवतानि पृथक् पृथक्। मलयं दर्दुरं चैव तदस्वेदनुदो निलः उपस्पृश्य ववौ युक्त्या सुप्रियात्मा शुकः शिवः। ततोऽप्यवर्षन्त गणाः दिव्याकुसुमवृष्टयः दिव्यदुन्दुभिघोषश्च दिक्षु सर्वासु शुश्रुवे। प्रववुच्चोत्तमावाताः ननृदुच्चाप्सरो गणाः
प्रजगुर्देवगन्धर्वाः वीणा प्रमुमुचुस्वरान् सशब्दोद्यां च भूमिं च प्राणिनां श्रवणानि च विवेशोच्चावसश्लक्ष्णः समूलय गुणान्वितः तस्मिन्नु परदे शब्दे दिव्ये श्रोद्रसुखे नृणां ददर्श भारतं सैन्यं विधानं विश्वकर्मणः बभूव हि समा भूमिः समन्तात् पञ्चयोजनं शाद्वलैर्बहुभिच्छन्नाः नीलवैडूर्यसन्निभैः तस्मिन् बिल्वा कपित्ता च पनसा बीजपूरकाः आमलक्यो बभूवुश्च शूदा च बलभूषणाः उत्तरेऽप्यकुरुभ्यश्च वनं दिव्योपभोगवद् आजगाम नदी दिव्या तीरजैर्बहुभिर्वृता चतुश्शालानि शुभ्राणि शाला च गजवाजिनां हर्म्य प्रसादसम्बाधाः तोरणानि शुभानि च सितमेघनिभं चाभि राजवेश्मसुतोरणं दिव्यमाल्यकृताकारं दिव्यगन्धसमुक्षितं चतुरश्रमसम्बादं शयनासनयानवन् दिव्यै सर्वरसैर्युक्तं दिव्यभोजनवस्त्रवन् उपकल्पितसर्वान्नं दौदनिर्मलभाजनं क्लृप्तसर्वासनं श्रीमन् स्वास्तीर्णशयनोत्तमं प्रविवेश महाबाहुः अनुज्ञातो महर्षिणा वेश्म तद्रत्नसम्पूर्णं भरतकैकेयीसुतः अनुजग्मुच्च सर्वे मन्त्रिणः स पुरोहिताः बभूवुच्च मुदा युक्ताः दृष्ट्वा तं वेश्म संविधिं तत्र राजासनं दिव्यं व्यजनं छत्रमेव च भरतो मन्त्रिभिः सार्धम् अप्यवर्तत राजवन् आसनं पूजयामास रामायाभिप्रणम्य च बालौ व्यजनमादाय नशीदस्य शिवासने आनुपूर्व्यान् निषेधुश्च सर्वे मन्त्रिपुरोहिताः ततः सेनापतिपज्जान् प्रशास्ता च निषेददुः ततस्तत्र मुहूर्तेन नद्यपायसकर्दमाः उपातिष्ठन्त भरतं भरद्वाजस्य शासनात् तासामुपयतः पाण्डुमृत्तिकलेपनाः रम्या चावसदा दिव्याः ब्राह्मणस्य प्रसादजाः तेनैव च मुहूर्तेन दिव्याभरणभूषिताः आगुर्विंशतिसहस्राः ब्रह्मणा प्रहिता स्त्रियः सुवर्णमणिमुक्ताभिः प्रवालेन च शोभिताः आगुर्विंशतिसहस्राः कुबेरप्रहिता स्त्रियः याभिर्गृहीतपुरुषः सोन्मादैव लक्ष्यते आगुर्विंशतिसहस्राः नन्दनादप्सरोगणाः नारदस्तुम्बुरुर्गोपः प्रभया सूर्यवर्चसः एते गन्धर्वराजानः भरतस्याग्रतो जगुः अलम्बुसामिश्रकेशि पुण्डरीकातवामना उपानृत्यंस्तु भरतं भरद्वाजस्य शासनात् यानि माल्यानि देवेषु यानि चैत्ररते वने प्रयागे तान्यदृश्यन्त भरद्वाजस्य तेजसा बिल्वामार्दङ्गिकासन् कांस्यग्राहा विभीतकाः अश्वत्था नर्तकाच्चासन् भरद्वाजस्य शासनात् ततः शरलताला च तिलकानक्तमालकाः प्रकृष्टास्तत्र सम्पेदुः कुब्जा भूद्वादवामनाः शिंशपामलगीजम्वः याश्चान्या कानने लताः प्रमदा विग्रहं कृत्वा भरद्वाजाश्रमे वसन् सुरासुराभापिबद पायसं च बुभुक्षिताः मांसानि च सुमेध्यानि भक्ष्यन्तां यावदिच्छत उच्चात्य स्नापयन्ति स्म नदीतीरेषु वल्गुषु अप्येकमेकं पुरुषं प्रमदा सप्तचाष्ट च संवाहन्त्य समापेदुः
नार्यो रुचिरलोचनाः परिमृज्य तथान्योन्यं पाययन्ति वराङ्गनाः हयान् गजान् करानुष्ट्रान् तथैव शुरभे सुधान् अभोजयन् वाहनपाः तेषां भोज्यं यथाविधिम् इक्षुंस मधुलाजां च भोजयन्ति स्म वाहनान् इक्ष्वाकुवरयोधानां चोदयन्तो महाबलाः नाश्वबन्धोऽश्वमाजानन् न गजं कुञ्जरग्रगः मत्तप्रमत्तमुदितां चमूसा तत्र सम्बभौ तर्पिता सर्वकामैस्ते रक्तचन्दनरूषिताः अप्सरो गणसंयुक्ताः सैन्यावाचमुदैरयन् नैवायोध्यां गमिष्यामः न गमिष्याम दण्डकान् कुशलं भरतस्यास्तु रामस्यास्तु तथा सुखम् इति पादादयोधा च हस्त्यश्वारोहबन्धकाः अनाथास्तं विधिं लब्ध्वा वाचमेतामुदैरयन् सम्प्रकृष्टा विनेदुस्ते नरास्तत्र सहस्रशः भरतस्यानुयातारः स्वर्गोऽयमिति चाब्रुवन् नृत्यन्ति स्म हसन्ति स्म गायन्ति स्म च सैनिकाः समन्तात् परिधावन्ति माल्योपेता सहस्रशः ततो भुक्तवतां तेषां ततन्नम् अमृतोपमम् दिव्यानुद्वीक्ष्य पक्ष्यांस्तान् अभवद्भक्षणे मदिगे प्रेक्षाशेट्यच्च वद्वच्च बलस्ताच्च सहस्रशः बभूवुस्ते भृशं तृप्ताः सर्वे चागतवाससः कुञ्जराच्च करोष्ट्राच्च कोष्वाच्च मृगपक्षिणः बभूवु सुप्रुतास्तत्र नान्यो ह्यन्यमकल्पयत् नाशुक्लवासास्तत्रासीन् क्षुदितो मलिनोऽपि वा रजसाध्वस्तकेशो वा नरः कच्चिददृश्यत आजैच्छापि च वाराहैः निष्ठानवरसञ्जयैः फलनिर्व्यूगसंसिद्धैः शुभैर्गन्धरसान्वितैः पुष्पध्वजवती पूर्णाः शुक्लस्यान्नस्य चाभिदः ददृशुर्विस्मितास्तत्र नरालौकी सहस्रशः बभूवुर्वनपार्श्वेषु कूपापायसकर्दमाः ताच कामदुगा गावः द्रुमाच्चासन्मधुच्युतः वाप्यो मैरेयपूर्णा च मृष्टमांसचयैर्वृताः प्रदप्तपिडरैश्चापि मार्गमायूरकौकुटैः पात्रीणां च सहस्राणि स्थालीनां नियुतानि च न्यर्बुदानि च पात्राणि शादकुम्भमयानि च स्थाल्यकुम्भ्यकरम्प्यच्च दधिपूर्णासु संस्कृताः यौवनस्तस्य गौरस्य कपित्तस्य सुगन्धिनः ह्रदा पूर्णा रसालस्य दत्नश्वेतस्य चाबरे बभूवु पायसस्यान्ये शर्कराया च सञ्चयाः कल्कां चूर्णकषायां च स्नानानि विविधानि च ददृशुर्भाजनस्तानि तीर्थेषु सरितां नराः शुक्लानं शुमतच्चापि दन्तधावनसञ्चयान् शुक्लां चन्दनकल्कां च समुद्रेष्वतिष्ठतः दर्पणान् परिमृष्टां च वाससां चापि सञ्चयान् पादुकोपानकां चैव युग्मान् यत्र सहस्रशः आञ्जनीकङ्गदान् कूर्चान् शस्त्राणि च धनूंषि च मर्मद्राणानि चित्राणि शयनान्यासनानि च प्रतिपानह्रदान् पूर्णान् करोष्ट्रगजवाजिनाम् अवगाह्य सुतीर्थां च ह्रदान् सोत्पलपुष्करान् आकाशवर्णप्रतिमान् स्वच्छतो यान् सुकाप्लवान् नीलवैडूर्यवर्णां च मृदून्यवससञ्चयान् निर्वापार्तान् पशूनां ते ददृशुस्तत्र सर्वशः व्यस्मयन्तमनुष्यास्ते स्वप्नकल्पं तदद्भुतं दृष्ट्वादित्यं कृतं तादृक् भरतस्य महर्षिणा इत्येवं रममाणानां देवानामिव नन्दने भरद्वाजाश्रमे रम्ये
सा रात्रिर्व्यत्यवर्तत प्रतिजग्मुच्यता नद्यः गन्धर्वाचयता गदम् भरद्वाजम् अनुज्ञाप्य ताच्च सर्वा वराङ्गनाः तथैव मत्ता मदिरोत्कटा नराः तथैव दिव्या गरुचन्दनोक्षिताः तथैव दिव्या विविधास्रगुत्तमाः पृथक् प्रकीर्णा मनुजै प्रमर्तिताः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे भरद्वाजादित्यं नाम 91तमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।